श्रीगजेन्द्रमोक्ष श्रीशुक उवाच। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम्। अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नषु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः। न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा नटश्चाकृतिभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु। दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः। चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूतासुहृदः समे गतिः। न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते। तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे। निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे। पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः। नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय। स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः। तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मितयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वा च कलया कृतः। यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः। तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः। स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः।
नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यश्च विप्लव तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वं सृजं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविराशित तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रस्यरुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छपीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। अथ श्रीविष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ
दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। नारायण कवच राजोवाच यया गुप्तसहस्राक्षः सवाहन रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं कथः ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत्। ॐ नमो नारायणायति विपर्ययमथापि वा करं न्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृद ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत्। वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं मस्त्रम्युदिक्षि मन्त्रमूर्तिर्भवेदबुधः सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतु मत्स्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विने दुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्टयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः
श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावात् सखो हुताशः गदे सनिस्पर्शन विमुस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढजिद प्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रघोरदृष्टिन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चर्मं च चन्द्र छायद्विषामन् द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं जाह्व स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च कृतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान् एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविद्रदिक्साक्षुभूयं तदीक्षते
स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मितयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं सह्यवेग
शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासीत् तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रस्यरुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छपीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। नारायण कवच राजोवाच यया गुप्तसहस्राक्षः सवाहन रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं कथः ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच
वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृक्षते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करं न्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत्। वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं अस्त्रमिहुदिक्षि मन्त्रमूर्धिर्भवेदबुधः सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतुमर्त्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्टयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽभ्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्याद् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान् नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावत् सखो हुताशः गदेश निस्पर्शन विमुस्फुलिङ्गे निष्पिण्ढि निष्पिण्डजिदप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे
पिशाच विप्रग्रघोरदृष्टीन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मी सप्रयुक्तो मम छिन्धि छिन्धि चर्मं च छन्द्रछायद्विषामन् द्विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः बुद्धिन्द्रियः मनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं जाहो स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्चथ क्रतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान् एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोर्हति गन्तुमीरितुं यथा नटश्चाकृतभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने
भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मितयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वा च कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यश्च विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासित तं दद्वदार्पमुपलभ्य जगन्निवासः
स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रस्य रुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। अथ श्रीविष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। नारायण कवच राजोवाच यया गुप्तसहस्राक्षः सवाहन रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं कथः ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृक्षते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो
कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा। करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु। न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि। साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत्। वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु। मकारं मस्त्रमिहुदिक्षि मन्त्रमूर्धिर्भवेदबुधः। सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे। ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं। विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दधानं मम सर्वरक्षां। नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो। दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः। जलेषु मा रक्षतुमर्त्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात्। स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः। विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः। रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः। रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान्। मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात्। दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात्। सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पार्थपथ्याद् द्वन्द्वाद्भयादृशभो निर्जितात्मा। यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः। नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः। देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृषीकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्ता नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं। दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावात् सखो हुताशः। गदे सनिस्पर्शन विमुस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढजिदप्रियासि। कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन्। त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टिन्। दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन्। त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि। चर्मं च चन्द्र छायद्विषामन् द्विषामघोनां हरपापचक्षुषां। यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च। सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा। सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ
प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु। रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः। बुद्धिन्द्रियः मनः प्राणान् पान्तु पार्षदभूषणः। यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः। यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया। तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः। पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः। विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः। प्रहापयां लोकभयं स्वनेन ग्रहस्थः समस्ततेजः। मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान्। एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्याधारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यः च कर्हिचित्। इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः। योगधारणयां स्वाङ्गं जाहो स मरुधन्वनि। तस्योपरि विमानेन गन्धर्वपतिरेकदा। ययो चित्ररथः स्त्रीर्भिः वृतो यत्र द्विजक्षयः। गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः। स वालखिल्यवचनां दस्थिन्यादाय विस्मितः। प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः। नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाश्च कृतुः। त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान्। एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम्। अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः। कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु। तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः। न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा नटश्चाकृतिभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु। दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः। चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूता सुहृदः समे गतिः। न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते। तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता
नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मितयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वा च कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यश्च विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्ववेदसं विश्वात्मामनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यक्षक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविराशित तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुणेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रस्यरुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छपीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार
ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम् इति श्रीगजेन्द्रमोक्षम्। अथ श्रीविष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः। आग्नेयामरविन्दाक्षो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः। स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। नारायण कवच राजोवाच। यया गुप्तसहस्राक्षः सवाहन रिपुसैनिकान्। क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं। भगवस्तन्ममाख्याहि वर्म नारायणात्मकम्। कथः ततायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच। वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृक्षते। नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच। धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः। कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म संह्योदभयागते। पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे। मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा। करं न्यासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु। न्यसेदृद ओङ्कारं विकारमनुमूर्धनि। साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत्। वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु।
मकारम् अस्त्रमिहुदीक्षि मन्त्रमूर्तिर्भवेदबुधः सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्या तेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत्। ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः जलेषु मा रक्षतुमर्त्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्यात् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावात् सखो हुताशः गदे सनिस्पर्शन विमुस्फुलिङ्गे निष्पिण्ढि निष्पिण्ढजिद प्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चर्मं च चन्द्र छायद्विषामन् द्विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानि नः बुद्धिन्द्रियः मनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः
यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्निदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्याधारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणयां स्वाङ्गं जाह्व स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीर्भिः वृतो यत्र द्विजक्षयः गगनान्यपततः सद्यः स विमानो हवाक्स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाश्च कृतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान् एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्ममिदं निजमाययार्पितं क्वचिद्विभातं क्वच तत्विरोहितम् अविद्रदिक्साक्षुभूयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्स्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतभिर्व्यचेष्टतो दुरत्ययानुक्रमणः समावतु दृग्दिक्षयो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतमव्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यस्य न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तान्यनुकालमृक्षते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपक्षिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय
निष्कारणायाद्भुतकारणाय सर्वाङ्गमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारडिच्छन्नचिदुष्मपाय तक्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो ललाय स्वांसेन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मातजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यन्धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोराप्त्यपि देहमव्यं करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमक्षरं ब्रह्म परमं परेश मध्यात्ममाध्यात्मितयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर अनन्तमद्यां परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन फल्ग्वाच कलया कृतः यथार्चिसोग्रः सवितुर्गभस्थयो निर्यान्ति सन्न्यासकृतः स्वरोचिषः तथा यतोऽहं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ् न स्त्री न षण्डो न पुमान् जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं प्रपश्यन्ति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्यवर्मणे नायं वेद स्वमात्मानं यच्छक्त्याहं धिया हतं तं दुरात्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् श्रीशुकदेव उवाच गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपशस्त्रिपुनिर्खिलात्मकत्वात् तत्राखिलामर्मयो हरिराविराशित तं दद्वदार्पमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयः सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूह्यमान चक्रायुधोऽभ्यगमदास्तु यतो गजेन्द्रः सोऽन्तस्य रस्यरुबलेन गृहीत आर्तो दृष्ट्वा गुरुत्वमतिहरिं ख उपात्मचक्रम् उच्छिप्य साम्बुजकरं गिरमाह कृच्छा नारायणाखिलगुरो भगवन्नमस्ते तं विच्छपीडितमजः सहसावतीर्य सग्राहमासु सरसः कृपजोज्वहार ग्रहाद्विपाटितमुखादरिणां गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियणाम् इति श्रीगजेन्द्रमोक्षम्। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः
उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रहराक्षसात् पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकल्मषन्निभः आग्नेयामरविन्दाक्षो मुसले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः स बाह्याभ्यन्तरे देहमव्याद्यामोदरो हरिः एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः एवं रक्षाविधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः नारायण कवच राजोवाच यया गुप्तसहस्राक्षः सवाहन रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बभुजे श्रियं भगवस्तन्ममाख्याहि वर्म नारायणात्मकं कथः ततायिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्रौदङ्मुखः कृतस्त्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म संह्योदभयागते पादयोर्जानुरुद्वोर्ध रुदरे हृद्यथोरसे मुखे शिरस्यानुपूर्वादो कारादिनी विन्यसेत् ॐ नमो नारायणायति विपर्ययमथापि वा करं न्यासं ततः कुर्याद् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्ठपर्वसु न्यसेदृदय ओङ्कारं विकारमनुमूर्धनि साकारं तु भ्रुवोर्मध्ये आकारं शिखया दशेत् वेकारं नेत्रयोर्जुञ्जा ओङ्कारं सर्वसन्धिषु मकारं मस्त्रमिहुदिक्षि मन्त्रमूर्धिर्भवेदबुध सविर्गसङ्गफलन्तं तत्सर्वदिक्षु विनिर्देशे ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भिर्युतं विद्यातेजस्तपो मूर्तिं मिमं मन्त्रमुदाहरेत् ॐ हरिविर्दध्यानं मम सर्वरक्षां नस्ताङ्गगृहे पद्मः पतेङ्गदष्टो दरारिचर्माशिगदेषु च पाषाणदधानोष्टगुणोष्टबाहुः
जलेषु मा रक्षतुमर्त्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात् स्थलेषु माया वटुवा मनोव्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गष्ट्वटव्याजिमुखादिषु प्रभु पाया नृसिंहो सुरयूथपारिः विमुच्यतो यस्य महाटहासं दिशो विनेदुर्यपतंश्च गर्भः रक्षत्वशो माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वथद्विप्रवासे सलक्ष्मणोऽव्याभरताग्रजोऽस्मान् मामोग्रधर्मादखिलात् प्रामात् नारायणः पातु नरश्च हासात् दत्तस्तयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धनात् सनत्कुमारोऽवतु कामदेवार्ध यशीर्षामापथि देवहेलनात् देवर्षिवर्यः पुरुषार्चनान्त कुर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पार्थपथ्याद् द्वन्द्वाद्भयादृशभो निर्जितात्मा यज्ञश्च लोकादवतात् जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कल्किः कले कालमलात् प्रयातु धर्मावनायोरुकृतावतारः मां केशवो गदया प्रतारभ्यात् गोविन्द आसङ्गवमाप्तवेणुः नारायणप्राण उदात्तशक्तिः मर्धन्दिने विष्णुररीन्द्रपाणिः देवोपराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृषिकेश उदार्धरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्यादनुसन्ध्य प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्ता नलतिग्ननेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्धिदन्दग्धरिसेनमासु कच्छं यथावात् सखो हुताशः गदे सनिस्पर्शन विमुस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढजिदप्रियासि कुष्माण्डवैनायकयक्षरक्षो भूतग्रहाचूर्णचूर्णयारिन् त्वं यातु धान प्रमथ प्रेतमात्रे पिशाच विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावकृष्टपूरितो भीमस्वनुर्हृदयानि कम्पयन् त्वन्तिग्मधारा शिवराशिसैन्य मीश प्रयुक्तो मम छिन्धि छिन्धि चर्मं च छन्द्र छायद्विषामन् द्विषामघोनां हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो निभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्यो होभ्य एव वा सर्वाण्येतानि भग्नाम रूपांस्त्रकीर्तिनाथ प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र तोभश्छन्दोमयः प्रभु रक्षत्वशेषः कृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरे नाम रूपयानायुधानिनः बुद्धिन्द्रियः मनः प्राणान् पान्तु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्यनानेन नः सर्वे यान्तु न समुमाद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषाणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षुः दिक्षुर्ध्वमनदः समान्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापयां लोकभयं स्वनेन ग्रहस्थसमस्ततेजः मघवन्नीदमाख्यातं वर्मनारायणात्मकं विजयस्य जसाञ्जेन दंशितो सुरयूथपान्
एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदावां संस्पृशे सद्यः साध्वसात् स विमुच्यते। न कुतश्चित् भयं तस्य विद्याधारयतो भवेत्। राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्या पुरा कश्चित् कौशिको धारयन् द्विजः। योगधारणयां स्वाङ्गं जाह्व स मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीर्भिः वृतो यत्र द्विजक्षयः। गगनान्यपततः सद्यः स विमानो हवाक् स्थिरः स वालखिल्यवचनां दस्थिन्यादाय विस्मितः। प्राच्यस्य प्राचि सरस्वत्यां स्नात्वा धाम स्वमन्वगात्। श्रीशुक उवाच यः इदं शृणुयात् काले यो धारयति चादृतः नं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाश्च क्रतुः त्रैलोक्यलक्ष्मी बुभुजे विनिर्जित्य मृधेशुरान्।